श्रीमात्रे नमः ध्यानं ध्यायेत् सुकलकपठितं शृण्वन्तीं श्यामलाङ्गीं न्यस्तेकाङ्घ्रिसरोजे शशिकलधरां वल्लकीं वादयन्तीं कल्हाराबद्धमालां नियमितविलसच्चूलिकां रक्तवस्त्रां मातङ्गीं शङ्खपत्रां मधुमदविवसां चित्रकोद्भासि भालाम् आराध्यमाता चरणाम्बुजेते ब्रह्मादयो विस्तृतकीर्तमायुः अन्ये परं वा विभवं मुनीन्द्राः परां श्रियं भक्तिपरेण चान्ये नमामि देवीं नवचन्द्रमौळेः मातङ्गिनीचन्द्रकलावतं सा प्राप्तिप्रतिपादितार्थं प्रबोधयन्तीं प्रियमादरेण विनम्रदेवस्थिरमौलिरत्नैः विराजितं ते चरणारविन्दम् आकृत्रिमाणं वचसां विशुक्लां पदां पदं शिक्षितनूपुराभ्यां कृताद्धयन्तीं पदवीं पदाभ्याम् आस्फालयन्तीं कलवल्लकीं तां मातङ्गिनीं सदृदयां धिनोमि लीलां सुकां शुद्धनितम्बबिम्बां तालीदलेनार्पितकर्णभूषां माध्वी मदोद्घूर्णितनेत्रपद्मां घनस्तनीं शम्भुवधूं नमामि तटिल्लता कान्तिमनर्घ्यभूषां चिरेण लक्ष्म्या नवरोम राज्या स्मरामि भक्त्या जगतामधीसे वलित्रयाढ्यं तममध्यमम्ब नीलोत्पलां सुश्रियमावहन्तम् कान्त्याकटाक्षैः का कमलाकराणां कदम्बमालां चितकेशपासं मातङ्गकन्ये हृदि भावयामि ध्यायेऽहमारक्तकपोलबिम्बं बिम्बाधरं न्यस्तललामरम्यमालोललीलालकमायताक्षम् मन्दस्मितं ते वदनं महेसि स्तुवेन्वहं शङ्करधर्मपत्नी मातङ्गिनीं वागधिदेवतां तां स्तुवन्ति ये भक्तियुता मनुष्याः परां श्रियं नित्यमुपाश्रयन्ति परत्र कैलासतले वसन्ति